వెల్కమ్ టు యూపీజీ పాఠశాల. జె రామకృష్ణः इति अस्मन्नामधेयं तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि. सम्प्रति नवाह्निक महाभाष्यस्य प्रथमाह्निकये पाठः प्रचलति. अद्य पाठस्य मुख्यांशाः भवन्ति शब्दस्य नित्यत्वम् अनित्यत्वम् इति विचारः, शब्दार्थसम्बन्धानां नित्यत्वप्रतिपादनं, सिद्धशब्दस्य मङ्गलार्थकत्वम् इत्येवमाद्याः अंशाः अद्यतने पाठे प्रस्तोष्यन्ते. अत्र अस्य पाठस्य उपोद्घातत्वेन रूपेण किञ्चिदिव प्रस्तूयते. ध्वनिव्यङ्ग्यः वर्णात्मकः शब्दः नित्यः इति मीमांसकाः अभिप्रयन्ति. ध्वनिरेव शब्दः स च अनित्यः इति वैशेषिकाणां मतम्. वैयाकरणमते वाक्यस्फोटात्मकः शब्दः नित्यः इत्येवं रीत्या शब्दस्य विषये नित्यत्वम् अनित्यत्वम् इति तत्तन्मतभेदेन प्रतिपादितम्. अतः अत्र कः पक्षः युज्यते इति संशयः आयाति. शब्दस्य नित्यत्वे अनित्यत्वे वा लक्षणं तु प्रवर्तनीयमेव इति भाष्यकाराणां सिद्धान्तः. सत्यं केषाञ्चिन्मते शब्दः नित्यः, अपरेषां मते सः शब्दः अनित्यः. नित्यो वा भवतु शब्दः, अनित्यो वा भवतु लक्षणं नाम सूत्रं तु प्रवर्तनीयमेव इति एकः अंशः. अनन्तरं भगवान् पाणिनिः शब्दार्थसम्बन्धानां स्रष्टा वा उत स्मर्ता वा इति शङ्कायां सः शब्दार्थसम्बन्धानां स्रष्टा न भवति किन्तु स्मर्ता एव इति सिद्धान्तितम्. एवं सिद्धे शब्दार्थसम्बन्धे इति वार्तिके सिद्धशब्दः मङ्गलार्थकः इत्येवमाद्याः अंशाः अत्र विचारयिष्यन्ते. अत्र शब्दस्य नित्यत्वं वा अनित्यत्वं वा इति आशयं मनसि निधाय सन्देग्ध्रा पृष्टं यथा किं पुनर्नित्यः शब्दः अहोस्वित् कार्यः इति. इतः पूर्वम् उपोद्घाते अस्माभिरुक्तं ध्वनिव्यङ्ग्यं वर्णात्मकं नित्यं शब्दं मन्यन्ते मीमांसकाः इति. एवं ध्वनिरेव शब्दः स च अनित्यः इति निगदन्ति वैशेषिकाः. वैयाकरणानां तत्र पक्षद्वयं. वर्णव्यतिरिक्तं पदस्फोटं नित्यं शब्दमिच्छन्ति केचिद्वैयाकरणाः. पदानां तदर्थानां च कल्पितत्वात् वाक्यस्फोटं नित्यं मन्यन्ते अन्ये वैयाकरणाः. एवं रीत्या सर्वेषाम् एतेषां मतानां परिशीलनात् परम् अयं संशयः जायते. नाम बाहुविध्यं तत्र प्रतीयते. एकैकः शास्त्रज्ञः एकैकया रीत्या वदति. अतः शब्दः नित्यः उत अनित्यः
इति शङ्कितुः आशयः। अत्र नित्य इति शब्दः कथं निष्पन्नः चेत् नित्यं भवः इत्यर्थे नि इति शब्दात् त्यब्नेर्ध्रुवे इति तद्धितप्रकरणे पठितेन वार्तिकेन त्यप् इति प्रत्ययः प्रवर्तते निशब्दात्। तत्र पकारस्य अनुबन्धलोपे नित्यशब्दः सिद्ध्यति। इदानीम् अयं प्रश्नस्तु अवशिष्टः, किं शब्दः नित्यो वा अनित्यो वा इति। तत्र भाष्यकारेण भगवता समाधानमुक्तं संग्रहे एतत् प्राधान्येन परीक्षितं नित्यो वा स्यात् कार्यो वा इति। तत्र उक्ताः दोषाः प्रयोजनान्यपि उक्तानि। तत्र त्वेषनिर्णयः यद्येव नित्यः अथापि कार्यः उभयथापि लक्षणं प्रवर्त्यम् इति। अयमेव अंश उपोद्घाते अस्माभिः प्रोक्तः। संग्रहे नाम व्याडिकृते लक्षश्लोकात्मके ग्रन्थे एतत् इत्युक्ते शब्दः नित्यो वा कार्यो वा, कार्यः इत्युक्ते अनित्यः इत्यर्थः इत्यंशः प्राधान्येन इत्युक्ते महता प्रबन्धेन परीक्षितं बहुभिः प्रकारैः विमृष्टं। नित्यो वा स्यात् नाम शब्दः नित्यः भवेद्वा, कार्यो वा इत्युक्ते अनित्यः भवेद्वा इति। तत्र इत्युक्ते नित्यत्वे अनित्यत्वे च दोषाः उक्ताः इत्युक्ते दोषाः कथिताः। नित्यत्वेपि केचन दोषाः, अनित्यत्वेपि केचन दोषाः सन्ति इति संग्रहे इदं सर्वं विमृष्टम्। प्रयोजनान्यपि नाम नित्यत्वे शब्दस्य नित्यत्वे अनित्यत्वे च प्रयोजनानि च उक्तानि निरूपितानि। एतावता किं जातं, शब्दस्य नित्यत्वे केचन दोषाः सन्ति, एवं शब्दस्य नित्यत्वे प्रयोजनानि च सन्ति, एवम् अनित्यत्वेपि केचन दोषाः कानिचन प्रयोजनानि सन्ति इत्यादिकं सर्वं तत्र संग्रहे निरूपितं वर्तते। तत्र इत्युक्ते द्विविधे विचारे कृते सति नाम नित्यो वा अनित्यो वा इति द्विविधे विचारे कृते सति एष निर्णयः इत्युक्ते अयं सिद्धान्तः कृतः। यथा यद्येव नित्यः नाम शब्दः नित्यो वा भवतु अथापि कार्यः अनित्यो वा भवतु उभयथापि शब्दस्य नित्यत्वे अनित्यत्वे च लक्षणं नाम व्याकरणसूत्रं प्रवर्त्यमेव अर्थात् अवश्यं प्रवर्तनीयमेव। प्रवर्त्यम् इत्यत्र प्रैषादिसर्गप्राप्तकालेषु कृत्याश्च इति सूत्रेण विध्यर्थे ण्यत्प्रत्ययः अत्र प्रवर्तते। एतावता शब्दानां नित्यत्वम् अनित्यत्वम् इति यत्पक्षद्वयं वर्तते तत्र नास्माकं नैर्भर्यम् उभयथापि स्वीकर्तुं शक्यते इत्येतावता अयं प्रकटकः समाप्तः। सम्प्रति अन्यः कश्चन नूतनः अंशः शब्दार्थसम्बन्धविषयिणी शङ्का सा। अत्र भाष्ये प्रश्नः कृतः, कथं पुनरिदं भगवतः पाणिनेराचार्यस्य लक्षणं प्रवृत्तम् इति। भगवतः पाणिनेः आचार्यस्य इत्युक्ते पूज्यस्य महर्षेः पाणिनेः इत्यर्थः। अत्र भाष्यकारेण पतञ्जलिना पाणिनेः विषये भगवच्छब्दः प्रयुक्तः।
कोऽसौ भगवान् नाम अत्र प्रसङ्गात् उच्यते ऐश्वर्यस्य समग्रस्य वीर्यस्य यशसः श्रियः ज्ञानवैराग्ययोश्चैव षण्णां भग इतीङ्गना भगम् अस्य अस्ति इत्यर्थे नाम भगन्नाम किं भग इति इङ्गना इति समग्रस्य ऐश्वर्यस्य समग्रस्य वीर्यस्य समग्रस्य यशसः समग्रस्य श्रियः एवं समग्रस्य ज्ञानस्य समग्रस्य वैराग्यस्य च इत्येवं षण्णानामपि भगः इति नाम अत्र भगशब्दः लिङ्गद्वये वर्तते भगम् इति भगः इति प्रकृते नपुंसकं ग्राह्यम् अतएव भगम् अस्य अस्ति इत्यर्थे मतु प्रत्ययः तदस्यास्त्यस्मिन् इति मतुप् इति सूत्रेण मतु प्रत्यये कृते उकारपकारण्बन्धलोपे भग मत् इति स्थिते मादुपधायाश्च मतोर्वो यवादिभ्यः इति सूत्रेण मकारस्य स्थाने वकारादेशे कृते भगवत् इति शब्दः निष्पद्यते ततः सुप्रत्यये विभक्तिकार्ये कृते सति भगवान् इति शब्दः प्रकृते भगवान् नाम ज्ञानी इत्यर्थः अनन्तरं कथं पुनरिदं भगवतः पाणिनेराचार्यस्य लक्षणं प्रवृत्तं लक्षणं नाम सूत्रम् इति कथं इत्युक्ते कया रीत्या प्रवृत्तं नाम प्रणीतम् इति कथम् इत्यत्र बहुवारमिदमागतं किं शब्दात् थमुप्रत्यये कृते कथम् इति शब्दः निष्पद्यते नाम अत्र प्रश्नस्य कथं पुनरिदं भगवतः पाणिनेराचार्यस्य लक्षणं प्रवृत्तमिति प्रश्नस्य आशयः सारः अयं भवति किं भगवान् पाणिनिः शब्दार्थसम्बन्धानां स्रष्टा भवति उत स्मर्ता स्रष्टा नाम किं भगवता पाणिनिना एव शब्दानां तेषाम् अर्थानां शब्दार्थानां सम्बन्धानां च सृष्टिः भगवता पाणिनिना कृता नाम ततः पूर्वं भगवतः पाणिनेः कालात् पूर्वं शब्दाः वा तेषाम् अर्थाः वा तेषां सम्बन्धाः एव नासन् अतः अयमेव तेषां त्रयाणां सृष्टिकर्ता इति वक्तव्यम् उत स्मर्ता स्मरति इति स्मर्त नैव शब्दार्थसम्बन्धाः पाणिनेः प्रागपि आसन्नेव ते कथं सिद्धाः इति भगवान् पाणिनिः केवलं स्मारयति वा इति शङ्कितुः आशयः अत्र समाधानमुक्तं नाम शब्दार्थसम्बन्धानां विषये उक्तं सिद्धे शब्दार्थसम्बन्धे अत्र भगवतः वार्तिककारस्य कात्यायनस्य आद्यमिदं वचनं भवति सिद्धे शब्दार्थसम्बन्धे इति सिद्धे शब्दे सिद्धे अर्थे सिद्धे सम्बन्धे च इति अत्र वक्तव्यं नाम शब्दश्च अर्थश्च सम्बन्धश्च येषां समाहारः शब्दार्थसम्बन्धं नाम समाहारद्वन्द्वे स नपुंसकम् इति समाहारे द्विगुः द्वन्द्वश्च नपुंसकलिङ्गे भवति इति नियमः तस्मिन् शब्दार्थसम्बन्धे तथा च शब्दे अर्थे सम्बन्धे च सिद्धे सति भगवतः पाणिनेः सूत्रं प्रवृत्तम् इत्यर्थः अत्र शब्दः इत्युक्ते गवादिः शब्दः अर्थः इत्युक्ते गवादीनां शब्दानाम् अर्थः इति तु स्पष्टं ज्ञायते सम्बन्धो नाम इति चेत् अत्र सम्बन्धः प्रत्यासत्य शब्दार्थयोरेव सम्बन्धः
अनयोर्द्वयोः नाम शब्दार्थयोः सम्बन्धः तादात्म्यम् इति वैयाकरणाः वयम् अभ्युपगच्छामः। सत्यं सिद्धे शब्दार्थसम्बन्धे इत्यनेन शब्दानाम् अर्थानां सम्बन्धानां च नित्यत्वमुक्तं। सिद्ध इति शब्दस्य कः अर्थः इत्याशयेन शङ्का कृता। अथ सिद्धशब्दस्य कः पदार्थः इति। कुतः इयं शङ्का आगता इत्युक्ते लोके सिद्धशब्दः नित्ये अर्थे अनित्ये च अर्थे प्रयुज्यते। अतः प्रकृते नाम अस्मिन् वार्तिके सिद्धशब्दार्थः कः इति प्रश्नस्य आशयः। अत्र नित्ये अर्थे कथं सिद्धशब्दः प्रयुज्यते, अनित्ये अर्थे कथं सिद्धशब्दः प्रयुज्यते इति अतीव निकटे एव पाठे आयास्यति। समाधानमुक्तं नित्यपर्यायवाची सिद्धशब्दः। अत्र वार्तिके सिद्धः इत्युक्ते नित्यशब्दस्य पर्यायवाचको भवति इति। कथं ज्ञायते इत्येत् यत् कूटस्थेषु अविचालिषु भावेषु वर्तते। तद्यथा सिद्धा द्यौः, सिद्धा पृथिवी, सिद्धमाकाशम् इति। अतः एतेषां त्रयाणां दृष्टान्तानां दर्शनेन नाम तत्र सर्वत्रापि एकैकस्मिन्नपि वाक्ये सिद्धाद्यौः, सिद्धा पृथिवी, सिद्धमाकाशम् इति सिद्धशब्दः यः वर्तते अत्र नित्यपर्यायः सिद्धशब्दः तद्वत् प्रकृतेऽपि इति। नित्यपर्यायवाची सिद्धशब्दः नाम नित्यलक्षणस्य अर्थस्य पर्यायवाचकः। अत्र मानं भगवता उक्तं यत् कूटस्थेषु इत्यादिना सिद्धमाकाशम् इत्येतावत्। अत्र कूटं नाम किं नाम कूटशब्दार्थः कः इति चेत् अयो घने शैलशृङ्गे श्रीराङ्गे कूटमस्त्रियाम् इति। अयो घनः शैलं शृङ्गं श्रीराङ्गम् इत्येवं रीत्या कूटशब्दस्य अर्थाः सन्ति। तद्वत् ये तिष्ठन्ति तेषु कूटस्थेषु अविनाशिषु इत्यर्थः। कः प्रत्ययः नाम अत्र कूटस्थ इत्यत्र कूट इत्युपपदपूर्वकात् स्था धातोः क प्रत्यये कृते आतो लोप इति चैति सूत्रेण आकारसोपे कूटस्थशब्दः निष्पद्यते। कूटस्थः इति शब्दस्य शाङ्करभाष्ये अविकम्प्यः इत्यर्थः वर्णितः। कूटस्थः इत्युक्ते अविकम्प्यः न विकम्प्यः इति। अमरकोशः सूचयति एकरूपतया तो यः कालव्यापी स कूटस्थः। यः एकरूपतया भवति कालव्यापी नाम निखिलेषु कालेषु सः कूटस्थः इति। एकेनैव स्वभावेन निरवधिकालस्य व्यापकः आकाशादिः अत्र दृष्टान्तः दत्तः भगवता सिद्धाद्यौः, सिद्धा पृथिवी, सिद्धमाकाशम् इति। एतावता सिद्धशब्दस्य नित्यपर्यायत्वम् अङ्गीकृत्य केचन दृष्टान्ताः उक्ताः। तदुपरि शङ्का कृता ननु च भोः कार्येष्वपि वर्तते नाम सिद्धशब्दः कार्येषु इत्युक्ते अनित्येष्वपि अर्थेषु वर्तते नाम प्रयुज्यते। तद् यथा सिद्धः ओदनः, सिद्धः सूपः, सिद्धा यवागूः इति। नाम सिद्धशब्दोऽयं त्रिलिङ्गे अस्ति इति सूचनार्थम् ओदनः, सूपः,
यवागोः इत्येवं रीत्या उक्तम्। एतावत् किं जातं, सिद्धशब्दः नित्यपर्यायवाची अपि अस्ति, अनित्यपर्यायवाची च अस्ति। यावता कार्येष्वपि वर्तते, नाम अनित्येष्वपि अर्थेषु यदा सिद्धशब्दः प्रवर्तते, कुत एतत् भवता उक्तं नित्यपर्यायवाचनो ग्रहणं न पुनः कार्ये यः सिद्धशब्दः इति नित्यपर्यायवाचने ग्रहणमिति कुतः आग्रहः? नाम अनित्येऽपि अर्थे अयं सिद्धशब्दः अस्ति वा प्रयुज्यते वा इति पूर्वपक्षिणः आशयः। तत्र भोः भवदुक्तं सत्यं, नाम सिद्धशब्दः भवदुक्तरीत्या नित्यपर्यायवाची अनित्यपर्यायवाची च यदा भवति, प्रकृते नित्यपर्यायवाचनग्रहणमित्यत्र किं नियामकम् इति चेत् पुनः भाष्यकाराः वदन्ति संग्रहे तावत् कार्यप्रतिद्वन्द्विभावात् मन्यामहे नित्यपर्यायवाचनो ग्रहणम् इति। इह अपि तदेव, नाम संग्रहनामके ग्रन्थे कार्यप्रतिद्वन्द्विभावात् इत्युक्ते कार्यशब्दस्य विरुद्धतेन व्यतिरिक्तार्थकः, नाम विरुद्धार्थकत्वेन नित्यशब्दः प्रयुक्तः इति, सिद्धशब्दः प्रयुक्तः इति हेतोः प्रकृते नित्यपर्यायवाचनः ग्रहणम् इति। अन्यदपि समाधानं तत्र उक्तं, नाम संग्रहे कार्यप्रतिद्वन्द्विभावात् मन्यामहे नित्यपर्यायवाचिनः सिद्धशब्दस्य ग्रहणम् इति। अथवा सन्ति एकपदान्यवधारणानि तद्यथा अभक्षः वायुभक्षः इति। अभक्षः इत्युक्ते अप एव भक्षयति, एवमेव वायुभक्षः इत्युक्ते वायुमेव भक्षयति इति गम्यते। वस्तुतः अभक्षः इत्यत्र एव शब्दः नास्ति, केवलम् अभक्षः, केवलं वायुभक्षः इति वर्तते। एव शब्दस्य तत्र अश्रवणेपि अप एव भक्षयति वायुमेव भक्षयति इति अवधारणार्थकतया अत्र केचन शब्दाः प्रयुज्यन्ते। एवम् इह अपि सिद्धे शब्दार्थसम्बन्धे इत्यत्रापि सिद्ध एव इत्युक्ते न साध्यः इत्यर्थो गम्यते। अत्र अवधारणानि इत्युक्ते निश्चयार्थबोधकानि। अभक्षः इत्यादिषु पूर्वोक्तया रीत्या यद्यपि अवधारणार्थकः एव शब्दः न श्रूयते, तथापि अप एव भक्षयति इत्याद्यर्थः लोके अस्ति। एवमेव वार्तिके नाम सिद्धे शब्दार्थसम्बन्धे इति वार्तिके एव शब्दस्य अभावेपि सिद्ध एव न साध्यः इत्युच्यते। तथा च शब्दः अर्थः तत्सम्बन्धश्च नित्य एव इत्यर्थः आयाति इति। एतावता किं जातं, सिद्धशब्दस्य नित्यपर्यायवाचित्वे प्रमाणद्वयमुक्तम्। आद्यं प्रमाणं सङ्ग्रहनामकग्रन्थः, द्वितीयं प्रमाणं भवति अवधारणार्थकत्वेन लोके तत्तच्छब्दानां प्रयोगः यथा तद्वदत्रापि अस्ति इति। पुनः तृतीयमपि समाधानमुक्तं, नाम सिद्धशब्दस्य नित्यपर्यायवाचित्वे। अथवा पूर्वपदलोपोऽत्र द्रष्टव्यः, अत्यन्तसिद्धः सिद्धः इति। तद्यथा देवदत्तः दत्तः, सत्यभामा भामा इति। नाम पूर्वपदलोपोऽत्र द्रष्टव्यः अत्यन्तसिद्धः इत्यस्मिन् अर्थे सिद्धशब्दः प्रयुज्यते। तत् कथं भवति भोः? अत्यन्तशब्दप्रयोगं विनापि केवलेन सिद्धशब्देन अत्यन्तसिद्ध इत्यर्थः कथमायाति इति शङ्का आयाति। तत्रोक्तं विनापि प्रत्ययं पूर्वोत्तरपदयोर्लोपो वा वाच्यः इत्येकं वार्तिकं। यथा देवदत्तः दत्तः देवः,
सत्यभामा भामा सत्य अत्र सत्यभामा इति शब्दात् परत्वेन कोऽपि प्रत्ययः नास्ति विनापि प्रत्ययं नाम पूर्वं कस्मिंश्चित् प्रत्यये परे सति पूर्वस्य कस्यचन शब्दस्य लोपः उक्तः प्रकृते तु प्रत्ययपरत्वं नास्ति अत एव विनापि प्रत्ययं पूर्वपदस्य उत्तरपदस्य च विकल्पेन लोपो वक्तव्यः नाम देवदत्तः इति पदम् अत्र कदाचित् पूर्वपदस्यैव लोपे दत्तः इति भवति कदाचित् उत्तरपदस्य नाम दत्तशब्दस्य लोपे केवलं देवः इति भवति उभयोर्लोपाभावे देवदत्तः इति तिष्ठत्येव एवमेव सत्यभामा इति शब्दः अत्र पूर्वपदस्य लोपे भामा इति उत्तरपदस्य केवलस्य लोपे सत्या इति इदं वैकल्पिकं तद्वत् प्रकृतेऽपि यथा सत्यभामा इति वक्तव्ये भामा इत्युक्ते अर्थबोधो जायते सत्या इत्युक्ते अर्थबोधो जायते तद्वत् अत्यन्तसिद्धः इति प्रयोक्तव्ये केवले सिद्धशब्दे प्रयुक्तेऽपि अयमर्थः ज्ञायते अतः अत्यन्तसिद्धः नाम नित्यः इत्यर्थः इति सिद्धशब्दस्य नित्यपर्यायवाच्यत्वे तृतीयमिदं प्रमाणम् अथवा चतुर्थं प्रमाणमत्र दीयते व्याख्यानतो विशेष प्रतिपत्तिर्न हि सन्देहादलक्षणम् इति कश्चन न्यायः अस्ति वैयाकरणानां नाम यत्र कुत्रापि अंशे अस्माकं संशयः आयाति चेत् तावता नाम संशयस्य सद्भावमात्रेण संशयः अस्ति अतः इदं शास्त्रम् अप्रमाणम् इति न कदापि वक्तुं शक्यते यत्र कुत्रापि संशयः अस्ति चेत् तन्निवृत्तये व्याख्यानं समाश्रयणीयं व्याख्यानतः विशेषप्रतिपत्तिः नाम कः अत्र विशेषः भेदः कः नाम अस्माभिः यः अर्थः चिन्तितः शास्त्रे यः अर्थः उच्यते इत्यनयोर्द्वयोर्मध्ये कः भेदः इत्येतादृशी प्रतिपत्तिः कथं भवति इत्युक्ते व्याख्यानतः इत्युक्ते पञ्चम्यास्तसिल् व्याख्यानात् इत्यर्थः सन्देहः अस्ति इत्येतावन्मात्रेण शास्त्रम् अलक्षणं नाम अननुष्ठापकं लक्षणं न भवति अतः व्याख्यानात् प्रकृते वार्तिके सिद्धशब्दः नित्यपर्यायवाची इति वयं व्याख्यास्यामः इति भाष्यकाराः दार्ढ्येन प्रतिपादयन्ति अनया रीत्या चतुर्थमिदं प्रमाणं सिद्धशब्दस्य नित्यपर्यायवाचित्वे एवं स्थिते अत्र शङ्का कृता इयं शङ्का अत्यन्तं साध्वी भोः सिद्धशब्दः उभयार्थकः अस्ति नाम नित्यपर्यायवाची च अस्ति अनित्यपर्यायवाची च अस्ति तादृशं सिद्धशब्दम् उच्चार्य सिद्धे शब्दार्थसम्बन्धे इति कथयित्वा अस्माकं सन्देहस्य उत्पादनापेक्षया नित्ये शब्दार्थसम्बन्धे इत्येव उच्यताम् संशयेव न भवति अतः एनम् आशयं मनसि निधाय पूर्वपक्षी पृच्छति किं पुनरनेन वर्ण्येन किं न महता कण्ठेन नित्यशब्दे उपात्तः यस्मिन् उपादीयमाने असन्देहः स्यात् अस्माकं सन्देहेन भवति नित्ये शब्दार्थसम्बन्धे इत्युक्ते सन्देहेन भवति अस्माकं सन्देहो जातः अस्य सन्देहस्य निवारणार्थम् आदौ एकं समाधानं ततः द्वितीयं ततः तृतीयं ततः चतुर्थं कुतः एतावान् क्लेशः भवताप्यनुभूयते नित्यशब्दे वार्तिककारैः कुतः नोपात्तः इति आक्षेप्तुः आशयः तदानीमुक्तं भोः किमर्थम् अत्र वार्तिके नित्यशब्दं त्यक्त्वा सिद्धशब्दः उक्तः इत्युक्ते मङ्गलार्थं मङ्गलं
అర్థః ప్రయోజనం యస్మిన్ తత్ మంగళార్థం. అర్థః నామ ప్రయోజనం ఇత్యర్థః. మాంగళికః ఆచార్యః మహతః శాస్త్రౌఘస్య మంగళార్థం సిద్ధశబ్దం ఆదితః ప్రయుంక్తే. మంగళాదీని శాస్త్రాణి ప్రధన్తే వీరపురుషాణి చ భవంతి ఆయుష్మత్పురుషాణి చ అధ్యేతారశ్చ సిద్ధార్థాః యథా స్యుః ఇది భాష్యకారైః ఉక్తం. నామ శాస్త్రాణి మంగళాదీని నామ యస్మిన్ శాస్త్రే ఆదౌ మంగళం అనుష్ఠీయతే తచ్ఛాస్త్రం ప్రథతే నామ విఖ్యాతం భవతి ఇత్యర్థః. అత్ర మగి సర్పణే ఇతి ధాతుః. తస్మాత్ ధాతోః మంగేరలచ్ ఇతి ఉణాదిసూత్రేణ अलच् प्रत्यये कृते नाम मगी अलच् इदित् इकारस्य इत्संज्ञा इदितो नुम् धातोः इति सूत्रेण नुमागमे कृते मंगल इति शब्दः नाम नकार नुमागमः आगतः मंग अल मंगल. मंगलं नाम किम् इत्युक्ते अगर्हित अभीष्टार्थ सिद्धिः मंगलम्. मांगलिकः इत्यत्र मंगलं प्रयोजनम् अस्या इत्यस्मिन् अर्थे मंगल इति शब्दात् प्रयोजनम् इति सूत्रेण तद्धितः ठक् प्रत्ययः विधीयते. ककारस्य संज्ञा किति च इति सूत्रेण मंगलशब्दे आदिवृद्धिः ठस्येक इति सूत्रेण इकादेश तेन मांगलिक सुप्रत्यय उत्तरसर्गे च मांगलिकः इति भवति. अत्र प्रशस्ताचरणं नित्यम् अप्रशस्त विवर्जनम् एतद्धि मंगलं प्रोक्तं ऋषिभिस्तत्त्वदर्शिभिः इति वचने मंगलस्य स्वरूपं वर्णितं. किं नाम मंगलम् इत्युक्ते प्रशस्तं कर्म यत्र अनुष्ठीयते तत् मंगलं. प्रशस्तस्य कर्मणः आचरणम्. एवं अप्रशस्तस्य कर्मणः विवर्जनं. कदा इत्युक्ते नित्यं सर्वदापि. प्रशस्तं यत् कर्म तत् कर्म अनुष्ठेयम्. अप्रशस्तं यत् कर्म तत् विवर्जनीयम्. एतद्धि मंगलं प्रोक्तं ऋषिभिस्तत्त्वदर्शिभिः इति मंगलस्य स्वरूपं वर्णितम्. अत्र महतः इति पदं प्रयुक्तं. महतः इत्युक्ते अत्यन्तं विस्तृतस्य इत्यर्थः. शास्त्रौघस्य इत्युक्ते प्रकृते शास्त्र नाम शब्दशास्त्रमिति हेतोः शब्दशास्त्राख्य प्रवाहस्य ओघः नाम प्रवाहः इत्यर्थः. आदितः इत्युक्ते आदौ. आदिशब्दात् आद्यादिभ्यो उपसंख्यानं सप्तम्यर्थे तस्य प्रत्ययः उक्तः. आदितः नाम आदौ इत्यर्थः. प्रधन्ते प्रथप्रख्याने इति धातुः भौवादिकः. तस्य धातोः लटि प्रथमपुरुषबहुवचने प्रथन्ते नाम विख्यान्ति इत्यर्थः. अनन्तरं वीरपुरुषाणि इति पदं प्रयुक्तं. वीराः पुरुषाः येभ्यः तानि वीरपुरुषाणि. येभ्यः शास्त्रेभ्यः पुरुषाः वीराः भवन्ति तेषां शास्त्राणां वीरपुरुषाणि इति नाम. अनन्तरं श्रोतॄणां परैः पराजय अभावात् शास्त्राणि वीरपुरुष. अनन्तरं वीरत्वं नाम किम् इत्युक्ते शास्त्रस्य श्रवणं ये ये कुर्वन्ति तेषां न कदापि पराजयः भवति. शास्त्राध्ययनं ये कुर्वन्ति शास्त्रं ये शृण्वन्ति तेषां न कदापि पराजयः. तदेव अत्र वीरत्वं नाम. अनन्तरम्
ఆయుష్మత్ పురుషాణి పూర్వత్ ఆయుష్మంతః పురుషాః ఏభ్యః నమ శాస్త్రార్థస్య అనుష్ఠానే ధర్మస్య ఉపచయాత్ ఆయుః వర్ధతే ఏ ఏ శాస్త్రం శ్రద్ధయా అధీయతే అవశ్యం తచ్ఛాస్త్రమేవ తేషాం అధ్యేతॄణాం ఆయుః వర్ధయతి ఇత్యత్ర నాస్తి శంక భగవతః వచనమిదం. అంతే ఉక్తం సిద్ధార్థాః యథా స్యుః ఇతి. అధ్యయన సమాప్తి రూపా యా సిద్ధిః తద్వందః. సిద్ధార్థ నామ సిద్ధః అర్థః येषां ते सिद्धार्थाः. अत्र सिद्धाः इत्युक्ते सिद्धिः का इत्युक्ते अध्ययनसमाप्तिरेव अत्र सिद्धिः. तादृशसिद्धिः येषां वर्तते ते सिद्धार्थाः. अतः सिद्धशब्दः किमर्थम् अत्र वार्तिके उपात्तः इत्युक्ते मङ्गलार्थम् इत्युक्तं. किञ्च अन्यदपि सिद्धशब्दः पूर्वोक्तरीत्या न केवलं कूटस्थेषु अविचालिषु भावेषु प्रयुज्यते किन्तु आभीक्ष्ण्येऽपि. सिद्धशब्दः यथा नित्यप्रहसितः नित्यप्रजल्पितः इति वर्तते. अत्र नित्यशब्दः न केवलं कूटस्थेषु औचालिषु भावेषु वर्तते. अत्र पुनः संदेह निवृत्तये नाम नित्यप्रहसितः नित्यप्रजल्पितः इत्युक्ते आभीक्ष्णेऽपि अर्थे नित्यशब्दः वर्तते, कूटस्थत्वरूपेऽपि अर्थे वर्तते. पुनः संशयनिवृत्त्यर्थं व्याख्यानतो विशेषप्रतिपदनियमः आश्रयणीय एव. अत एव पश्यतीति आचार्यः मंगलार्थस्यैव सिद्धशब्दः आदितः प्रयुक्तो भविष्यति श्यक्ष्यामि च एनं नित्यपर्यायवाचनं वर्णयितुम् इति. नाम अहं शक्ष्यामि कथं किमिति इत्युक्ते एनं सिद्धशब्दं नित्यपर्यायवाचनम्. अत्र वार्तिके प्रयुक्तः सिद्धशब्दः नित्यपर्यायवाची एव न तु अनित्यपर्यायवाची इति शक्ष्यामि. अनया रीत्या वार्तिके अस्मिन् नित्यशब्दं परित्यज्य सिद्धशब्द एव उपात्तः. एतावता अस्मिन् पाठे ये ये अंशाः विचारिताः ते संग्रहरूपेण शब्दस्य नित्यत्वं वा अनित्यत्वं वा इति शंका. यतोहि तत्तच्छास्त्रकाराणां मतभेदेन उभयं वर्तते, मतद्वयमपि. अतः अस्माकं मते किम् इत्युक्ते शब्दः नित्यो वा भवतु अनित्यो वा भवतु लक्षणं तु प्रवर्तनीयमेव इति. अत्र आदौ उक्तं संग्रहेदं प्राधान्येन परीक्षितं संग्रहकारेणैव अयं निर्णयः कृतः इति. द्वितीयः अंशः शब्दार्थसम्बन्धानां नित्यत्वं. नाम भगवान् पाणिनिः शब्दार्थसम्बन्धानां स्रष्टा न किन्तु स्मर्ता एव. अतएव शब्दः नित्यः तच्छब्दस्य अर्थोऽपि नित्यः तेषां शब्दार्थानां सम्बन्धोऽपि नित्यः इति द्वितीयः अंशः प्रस्तुतः. तृतीयः अंशः सिद्धे शब्दार्थसम्बन्धे इति वार्तिके सिद्धशब्दः नित्यपर्यायवाची अस्ति अनित्यपर्यायवाची इति श्रूयते. प्रकृते कः अर्थः स्वीकार्यः इति चेत् चतुर्भिः प्रमाणैः प्रकृते सिद्धशब्दः नित्यपर्यायवाची एव इति समाहितं. तदुपरि शंका कृता एवं रीत्या सिद्धशब्दः नित्यपर्यायवाची अत्र गृह्यते वा नित्यपर्यायवाची गृह्यते यदा अस्माभिः शंका कृता तच्छंकायाः निवृत्तये तत्र भवद्भिः चत्वारि समाधानानि उक्तानि. तदपेक्षया नित्ये शब्दार्थसम्बन्धे इत्येव कुतः नोक्तम् इत्युक्ते अत्र वार्तिके नित्यशब्दं परित्यज्य सिद्धशब्दस्य ग्रहणे हेतुः मंगलम् इति. अतः मंगलार्थमेव
सिद्धशब्दः वार्तिककारैः अत्र प्रयुक्तः इत्येते अंशाः अस्मिन् पाठे विचारिताः इति शम्.